हरिः ओम शान्तिः शान्तिः शान्तिः। पंचायुध स्तोत्रम्। प्रत्येक श्री वैष्णवों को पंचायुध स्तोत्र का नित्य ही पाठ करना चाहिए। आइए भक्तवत्सल भगवान श्रीमन नारायण के दिव्य अस्त्र शस्त्रों की प्रसन्नता के लिए इस स्तोत्र का पाठ हित करें। इसके नित्य पाठ करने से जादू टोना, रोग व्याधि, शत्रु पीड़ा आदि समस्त विघ्न बाधाओं में शीघ्रता के साथ लाभ प्राप्त होता है। हरि ओम शांति शांति शांति। स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाश विष्णोश्चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोऽग्रकण्ठ छेदाक्षरच्छोणितदिग्धधारं तं नन्दकमनाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। यज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्या शनिबाणवर्षं शाङ्गं सदाहं शरणं प्रपद्ये। इमं हरे पञ्चमहायुधानां स्तवं पठेद्योऽनुदिनं प्रभाते समस्तदुःखानि भयानि सद्य पापानि नश्यन्ति सुखानि सन्ति। वनीरणे शत्रुजलाग्निमध्ये यद्रेच्छयापत्सु महाभयेषु इदं पठन् स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः। भोगे रोगभयं सुखे क्षयभयं वित्ते च राज्ञो भयं विद्यायां कलिभिस्तपे कर्णभिः रूपाद्भयं योषिति। इष्टे शोकभयं रणे रिपुभयं काये कृतान्ताद्भयं चेत्थं जन्म निरर्थकं क्षितितले विष्णोः पदं निर्भयम्। भोगे रोगभयं सुखे क्षयभयं वित्ते च रागो भयं विद्यायां कलिभिस्तपे कर्णभिः रूपाद्भयं योषिति। इष्टे शोकभयं ऋणे रिपुभयं काये कृतान्ताभयं चेत्थं जन्म निरर्थकं क्षितितले विष्णोपदं निर्भयम्। हरिः ओम। शान्तिः शान्तिः शान्तिः।